त्वद्वपुर्नवगलाय कोमलं प्रेमदोहनमशेषमोहनम् ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसोऽक्रमात् तद्युलोकनरतास्ततस्ततः गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टय स्त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरता स्त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणधुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलं ताळसञ्जलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्वृजाङ्गनाः निर्विशङ्गभवदङ्गदर्शनीः खेचरीः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ता धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुमुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत्याकुला मुहुरिमाः समामुहन् प्रत्यहं च पुनरिद्धमङ्गनाश्चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावान्मोक्षोपायो यत्नतः स्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश।